आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ
ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्। ॐ आकृष्णेन रजसा वर्तमानो निवेश्यन् अमृतं मत्यं च
हिरण्मयेन सविता रथेन देवो याति भुवनानि पश्यन्